मात की जय। जय भगवती देवी नमो वरदे। जय पाप विनाशिनी बहुफल दे। जय शोभनि शुंभ कपाल धरे। प्रणमामि तु देवी नरार्ति हरे। जय चंद्र दिवाकर नेत्र धरे। जय पावक भूषित वक्रवरे। जय भैरव देह निलीन परे। जय अंधक दैत्य विशोष करे। जय महिषाभिमर्दिनी शूल करे। जय लोक समस्तक पाप हरे। जय देवी पितामह विष्णुते। जय भास्कर शिरो वनते। जय खनमुख सायुध ईशुनुते। जय सागर गामिनी शंभुनुते। जय दुख दरिद्र विनाश करे। जय पुत्र कलत्र विवृद्धि करे। जय देवी समस्त शरीर धरे। जय नाक विदर्शिनी दुख हरे। जय व्याधि विनाशिनी मोक्ष करे। जय वांछित दायिनी सिद्धि करे। जय जय अम्बे माँ। जय जय अम्बे माँ। जय जय अम्बे माँ। बोलो जय जय अम्बे माँ। जय जय अम्बे माँ। जय जय दुर्गे माँ। जय जय अम्बे माँ। बोलो जय जय दुर्गे माँ। जय भगवती देवी नमो वरदे। जय पाप विनाशिनी बहुफल दे। जय शुंभनि शुंभ कपाल धरे। प्रणमामि तु देवी नरार्ति हरे। अमृताभिषेकं फलसिद्धिरस्तु श्री अंबिकायै नमो नमः। अभिषेकार्थे તમે માતાજીની મૂર્તિ હાથમાં લઈ લો. તમે પાણી ચડાવો, સ્નાન કરાવો માતાજીને. ગંગા સિંધુ સરસ્વતી ચ યમુના ગોદાવરી નર્મદા કાવેરી સરયો મહેન્દ્ર તનયા ચરમનવતી વેદિકા क्षिप्रा वेद्रवती महासुर नदी ख्याता गया गंडकी पूर्णा पूर्ण जले समुद्र सहिता स्नानं सदा मंगलम. बस फुलफुलीची करो माताजीने. शुद्धोदक स्नानं समर्पयामि श्री अंबिकायै नमो नमः. માતાજીને આપણે ઉપરતા સારી મૂકેલા છે અને ચોખા દાણા ચડાવી આપો. ઓમ યા દેવી સર્વભૂતેષુ લજ્જા રૂપેણ સંસ્થિતા નમસ્તસ્યૈ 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 નમો નમઃ ચડાવી દેવો. વસ્ત્રાંતે ઉપવસ્ત્રાંતે અક્ષતાનમ સમર્પયામિ શ્રી અંબિકાयै નમો નમઃ. એક એક ચમચી પાણી થાળી મૂકી આપો. વસ્ત્રાંતે ઉપવસ્ત્રાંતે આચમનીયમ જલમ સમર્પયામિ. માતાજીને કંકુ અને ચંદનના તિલક કરો બંને જણા. ओम कंकुमं कामिनादिवियं कामिनी कामसंयुतं कंकुमेन चितमया देव प्रिहाणां परमेश्वरी श्रीखण्डं चन्दनं दिव्यं गन्धाज्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यतां. चोखा चढ़ावी आपो. अक्षताश्च सुरश्रेष्ठ कंकुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाणां परमेश्वरी अक्षतानं समर्पयामि. फूल चढ़ावी आपो. माल्यादीनि सुगन्धीनि मालयत्यादीनि वै प्रभो मयोनितानि पुष्पाणि पूजार्थं प्रतिगृह्यतां. पुष्पं समर्पयामि श्री अंबिकायै नमो नमः. ने तमे अबीर गुलाल सिंदूर चढ़ाव्यो माताजीने. अबीरे आयुषो वृद्धि गुलाले प्रीतिवर्धनं सिंदूरेण समायुक्तं सौभाग्यं प्रतिगृह्यतां. सौभाग्य परिमद्रव्यं समर्पयामि श्री अंबिकायै नमो नमः. आ त्रीजी आंगળી सिंदूर पकड़ी मूको. ओम या देवी सर्वभूतेषु सौभाग्य रूपेण संस्थिता नमस्तस्यै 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 नमो नमः. माताजीना हाथમાં જે લાગેલો છે તમારા શેઠામાં જરા
समानाय नमः पगे लागी जाओ परब्रह्मणे परमात्मने नमः एक चमची पानी मूकी आपो थाळीમાં मध्ये जलं समर्पयामि अतः पुनः भोजयेत् पाछो जमाडो ह्रीं प्राणाय नमः ह्रीं अपानाय नमः ह्रीं ध्यानाय नमः ह्रीं उदानाय नमः ह्रीं समानाय नमः बे चमची पानी मूकी आपो उत्तराभूषणं हस्त मुख प्रक्षालनार्थे नैवेद्यान्ते आचमनीयं जलं समर्पयामि श्री अंबिकायै नमो नमः पुष्पं धूपं दीपं नैवेद्यं समर्पयामि श्री वरुणदेवताभ्यो नमो नमः ओम दीर्घानाघानदयोः गिरिहद्रिण विष्णुपदानि च तेनायुः प्रमाणेन पुण्यं पुण्याः दीर्घमायुर्वस्तुति भवन्तो ब्रुवन्तो तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुर्वस्तु ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः ओम दीर्घानाघानदयोः गिरिहद्रिण विष्णुपदानि च तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुर्वस्तुति भवन्तो ब्रुवन्तो तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुर्वस्तु मुखं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् ॐ दीर्घानाघानदयोः गिरिहद्रिण विष्णुपदानि च तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुर्वस्तुति भवन्तो ब्रुवन्तो तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुर्वस्तु एमने भी लगा अभी दो मिनट તમે ટીપે ટીપે બંને જણા હવે પાણી થાળીમાં મૂક્યા કરજો ઓમ શિવાપહ સંતોઃ સંતો શિવાપહ અસ્તુ સૌમનસ્યમ્મ અક્ષતા પાંતુ સૌમલ્યશાસ્તો પુનઃક્ષતા પાંતુ આયુષ્યમસ્તો પુષ્પાણિ પાંતુ સોશ્રિયમસ્તો સકલતાંબુલાનિ પાંતુ ऐश्वर्यमस्तु પુગીફલાનિ પાંતુ બહુફલમસ્તુ દક્ષિણા પાંતુ બહુદયં ચાસ્તુ પુનરત્રાપહ પાંતુ દીર્ઘમાયુઃ શ્રેયઃ પ્રશાંતિ પુષ્ટિ તુષ્ટિ શ્રેયસો વિદ્યા વિનવિતં બહુપુત્રં બહુધनं ચાયુષ્યં ચાસ્તુ અસ્તુ यकृत्वा सर्वेदज्ञ क्रियाकर्मारम्भा शोभाः शुभनाः व्रतन्तिं कृत्वारिकजो सामाथर्वा श्रीवर्धनं भूषणपदं सग्नुदां भवद्भिर्नुग्नाथः पुण्यं पुण्याहं वाचयिष्येवा जताम् ॐ शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु अयपः सन्तु शिवाः अस्तु सोमनं ॐ शिवापः सन्तु शिवारितवः सन्तु शिवा औषधयः सन्तु शिवा वनस्पतयः सन्तु शिवा नद्यः सन्तु शिवा गिरयः सन्तु शिवा आहुतयः सन्तु अहोरात्रे शिवे स्यादाम् ओम शुक्लांगरका बुध बृहस्पति शनिश्चर राहु केतु सोम सहित आदित्य पुरुगा सर्वे ग्रह प्रियताम भगवान नारायण प्रियताम भगवान पर्जन्य प्रियताम भगवान स्वामी महासेनः प्रियमताम पुण्यं पुण्याहं वाचयिष्ये वाच्यताम बस पगे लागी डायो ओम ब्रह्मं पुण्यं महज्जच्च सृष्टि-उत्पादनकारकं वेदवृक्षोपवन्नित्यं तत् पुण्याहं ब्रुवन्तु नः बन्ने जना बोलवानुं भो देवाः भो ब्राह्मण मह्यम सहकुटुंबिने महाजन होम कर्म नास्ते पुण्याहं कल्याणं कल्याणं कर्मरिज्यता अस्तु श्रीः थाळीમાં જે પાણી છે તે પોતાના શરીર પર છાંટ્યા કરો ओम भगं ते वरुणो जाजा भगं सूर्यो बृहस्पति भगमिन्द्रश्च वायुश्च भगं सप्तो दयो स्वस्ति न इन्द्रो विदस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षोरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु बस भाई તમે એક ચમચી પાણી પકડો અભિષેક વાચે બ્રાહ્મણસ્ય દક્ષિણા તેન કર્માદિશઃ પ્રિયતાન્નમમ મૂકી દો સૂર્ય શશાંકવં હૃનયના वन्दे मुकुन्दं प्रिया वन्दे भक्तजनाश्रयं च वरदां वन्दे शिवां शङ्कराभ्यां नमो नमः शिवलिंग ऊपर चढ़ावी दो ध्यानार्थे इदं पुष्पं समर्पयामि डाबा हाथમાં ચોખાનો દરિયો લઈ લો
બે દાણા ચોખા પેલા યંત્ર ઉપર ચડાવ્યા કરજો. શ્રીમ સૂર્યાય નમઃ સૂર્યમાં સ્થાપયામિ. ચંદ્રમસે નમઃ ચંદ્રમસીમાં સ્થાપયામિ. ભૌમાય નમઃ ભૌમમ સ્થાપયામિ. શુક્રાય નમઃ શુક્રમ આવાહયામિ સ્થાપયામિ. શનેશ્વરાય નમઃ શનેશ્વરમ આવાહયામિ સ્થાપયામિ. રાહવે નમઃ રાહુમ આવાહયામિ સ્થાપયામિ. કેતવે નમઃ કેતુમ આવાહયામિ સ્થાપયામિ. અધિદેવતાય નમઃ સ્થાપયામિ.